श्रीकाशी विश्वनाथस्तोत्रम् कंठे यस्य लसत्करालगरलं गंगाजलं मस्तके वामांगे गिरिराजराजतनया जाया भवानी सती नंदिस्कंदगणाधिराज सहिता श्री विश्वनाथ प्रभु काशी मंदिर संस्थितोऽखिल गुरुर्देयात् सदा मंगलम्। यो देवैरसुरैर्मुनीन्द्रतनयैर्गन्धर्वयक्षोरगैर्नागैर्भूतलवासिभिर्द्विजवरैः संसेवितः सिद्धये या गंगोत्तरवाहिनी परिसरे तीर्थैरसंख्यैर्वृता सा काशी त्रिपुरारिराजनगरी देयात् सदा मंगलम्। तीर्थानां प्रवरा मनोरथकरी संसारपारापरा नन्दानन्दि गणेश्वरैरुपहिता देवैरशेषैः स्तुता या शम्भोर्मणिकुण्डलैककणिका विष्णोस्तपोदीर्घका सेयं श्रीमणिकर्णिका भगवती देयात् सदा मंगलम्। एषा धर्मपताकिनी तटरुहा सेवावसन्नाकिनी पश्यन्पातकिनी भगीरथतपः साफल्यदेवाकिनी प्रेमारूढपताकिनी गिरिसुता साकेकरा स्वाकिनी काश्यामुत्तरवाहिनी सुरनदी देयात् सदा मंगलम्। विघ्नावासनिवासकारणमहा गण्डस्थलालम्बितः सिन्दूरारुणपुञ्जचन्द्रकिरण प्रच्छादिना गच्छभिः श्रीविश्वेश्वरवल्लभो गिरिजया सानन्दकानन्दितः स्मेरास्यस्तव ढुण्डिराजमुदितो देयात् सदा मंगलम्। केदारः कलशेश्वरः पशुपतिर्धर्मेश्वरो मध्यमो ज्येष्ठेषु पशुपश्च कन्दुकशिवो विघ्नेश्वरो जाम्बुकः चन्द्रेशो ह्यमृतेश्वरो भृगुशिवः श्रीविद्धकालेश्वरो मध्येशो मणिकर्णिकेश्वर शिवो देयात् सदा मंगलम्। गोकर्णस्त्वथ भारभूतनुदनः श्रीचित्रकूप्तेश्वरो यक्षेशस्तिलपर्णसङ्गमशिवो शैलेश्वरः कश्यपः नागेशोऽग्निशिवो निधीश्वर शिवो गस्तीश्वरस्तारक ज्ञानेशोऽपि पितामहेश्वर शिवो देयात् सदा मंगलम्। ब्रह्माण्डं सकलं मनोषितरसैरत्नैः पयोभिर्हरं खेलैः पूरयते कुटुम्बनिलयान् शम्भोर्विलासप्रदा नानादिव्यलता विभूषितवपुः काशीपुराधीश्वरी श्रीविश्वेश्वरसुन्दरी भगवती देयात् सदा मंगलम्। या देवी महिषासुरप्रमथनी या चण्डमुण्डापहा या शुम्भासुररक्तबीजदमनी शक्रादिभिः संस्तुता या शूलासिधनुशराभयकरा
दुर्गादिसन्दक्षिणा माश्रित्याश्रितविघ्नसंशमयतु देयात् सदा मङ्गलम्। आद्या श्रीर्विकटा ततस्तु विरजा श्रीमङ्गला पार्वती विख्याता कमला विशालनयना ज्येष्ठा विशिष्टानना कामाक्षी च हरिप्रिया भगवती श्रीघण्टघण्टादिका मौर्या षष्टिसहस्रमातृसहिता देयात् सदा मङ्गलम्। आदौ पञ्चनदं प्रयागमपरं केदारकुण्डं कुरु क्षेत्रं मानसकं सरोमृतजलं श्रावस्यतीर्थं परम्। मत्स्योदर्यथ दण्डखाण्डसलिलं मन्दाकिनी जाम्बुकं घण्टाकर्णसमुद्रकूपसहितो देयात् सदा मङ्गलम्। रेवाकुण्डजलं सरस्वतीजलं दुर्वासकुण्डं ततो लक्ष्मीतीर्थलवाङ्कुशस्य सलिलं कन्दर्पकुण्डं तथा दुर्गाकुण्डमसीजलं हनुमतः कुण्डप्रदापोर्जितः प्रज्ञानप्रमुखानि वः प्रतिदिनं देयात् सदा मङ्गलम्। आद्यः कूपवरस्तु कालदमनः श्रीवृद्धकूपोपरो विख्यातस्तु पराशरस्तु विदितः कूपः सरो मानसः। जैगीषव्यमुनेः शशाङ्कनृपतेः कूपस्तु धर्मोद्भवः ख्यातः सप्तसमुद्रकूपसहितो देयात् सदा मङ्गलम्। लक्ष्मीनायकबिन्दुमाधवहरिर्लक्ष्मीनृसिंहस्ततो गोविन्दस्त्वथ गोपिका प्रियतमः श्रीनारदः केशवः। गङ्गाकेशववामनाख्यतदनुश्वेतो हरिः केशवः प्रह्लादादिसमस्तकेशवगणो देयात् सदा मङ्गलम्। लोलार्को विमलार्कमायुखरविः संवर्तसंज्ञो रविर्विख्यातो द्रुपदुःखकोल्कमरुणः प्रोक्तोत्तरार्को रविः। गङ्गार्कस्त्वथ वृद्धवृद्धिविबुधा काशीपुरी संस्थिताः सूर्या द्वादश संज्ञकाः प्रतिदिनं देयात् सदा मङ्गलम्। आद्यो ढुण्डिविनायको गणपतिश्चिन्तामणिः सिद्धिदः सेनाविघ्नपतिस्तु वक्त्रवदनः श्रीपाशपाणिः प्रभुः। आशापक्षविनायकाप्रशकरो मोदादिकः षड्गुणो लोलार्कादिविनायकाः प्रतिदिनं देयात् सदा मङ्गलम्। हेरम्बोनलकूबरो गणपतिः श्रीभीमचण्डीगणो विख्यातो मणिकर्णिका गणपतिः श्रीसिद्धिदो विघ्नपः। मुण्डश्चण्डमुखश्च कष्टहरणः श्रीदण्डः स्तो गणः श्रीदुर्गाख्यगणाधिपः प्रतिदिनं देयात् सदा मङ्गलम्। आद्यो भैरवभीषणस्तदपरः श्रीकालराजः क्रमात् श्रीसंहारकभैरवस्त्वथरुरुञ्चोन्मत्तको भैरवः। क्रोधश्चण्डकपालभैरववरः श्रीभूतनाथादयो
ह्यष्टौ भैरवमूर्तयः प्रतिदिनं देयात् सदा मङ्गलम् आधातोऽम्बिकया सह त्रिनयनः सार्धं गणैर्नन्दितां काशीमाशु विशन्हरः प्रथमतो वार्षध्वजेव स्थितः आयाता दशदेनवः सुकपिला दिव्यैः पयोभिर्हरं ख्यातं तद्वृषभध्वजेन कपिलं देयात् सदा मङ्गलम् आनन्दाख्यवनं हि चम्पकवनं श्रीनैमिषं खाण्डवं पुण्यं चैत्ररथं त्वशाकविपिनं रम्भापनं पावनं दुर्गारण्यमथोऽपि गैरववनं वृन्दावनं पावनं विख्यातानि वनानि वः प्रतिदिनं देयात् सदा मङ्गलम् अलिकुलदलनीलः कालदंष्ट्राकरालः सजलजलदनीलो व्यालयज्ञोपवीतः अभयवरदहस्तो डामरोद्दामनादः सकलदुरितभक्षो मङ्गलं वो ददातु अर्धाङ्गे विकटा गिरीन्द्रतनया गौरी सती सुन्दरी सर्वाङ्गे विलसद्विभूतिधवलो कालो विशाले क्षणः वीरेशः सह नन्दिभृङ्गिसहितः श्रीविश्वनाथः प्रभुः काशीमन्दिरसंस्थितोऽखिलगुरुर्देयात् सदा मङ्गलम् यः प्रातः प्रयतः प्रसन्नमनसा प्रेमप्रमोदाकुलः ख्यातं तत्र विशिष्टपादभुवनेशेन्द्रादिभिर्यत्सुतम् प्रातः प्राङ्मुखमासनोत्तमगतो ब्रूयात् शृणोत्यादराट् काशीवासमुखान्यवाप्य सततं प्रीते शिवे धूर्जटी प्रीते शिवे धूर्जटी प्रीते शिवे धूर्जटी इति श्रीमच्छङ्कराचार्यविरचितं काशीविश्वनाथस्तोत्रं सम्पूर्णम्।